भद्रं कर्णेभिःशृणुजामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 भद्रं कर्णेभिःशृणुजामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पापमापामपः सर्वाः अस्मादस्मादितोमुतः अग्निर्वायुश्च सूर्यश्च सहसं च स्करर्धिजा वायुमश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुता महानाम् निर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुता अपाश्न्युष्णिमपारक्षः अपाश्न्युष्णिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रम् देवीरजिताश्च भुवनम् देवसूवरीः आदित्यानदितिम् देवीम् योनिरोर्ध्वमुदेशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः स्मृडीका सरस्वती मा ते व्योमसन्दृशी स्मृतिः प्रत्यक्षमेतिह्यम् हनुमानश्चतुष्टयम् एतैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमा दत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणम् नदीव प्रभवात् काचित् अक्षय्यात्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुः सती न निवर्तते एवम् नानासमुत्थानाः कालाः संवत्सरग्रश्रिताः अनुषश्च महषश्च सर्वे समभयन्त्रितम् सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरम् विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्त्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगुंहिशिरो नानामुखे कृत्स्नन्दर्दुलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितम् द्वेऽवदिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रम् ते अन्यद्यजतन्ते अन्यत् विषरूपे अहनेद्यौरिवासि विश्वाहि माया अवसस्वधावः भद्राते पूषन्निहरातिरस्मिति नात्र भुवनम् न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमम् विद्यात् एतद्वै संवत्सरस्य प्रियतमगुम् रूपम् योऽस्य महानर्ध उत्पत्स्यमानो भवति इदम् पुण्यम् कुरुष्वेति तमाहरणम् दद्यात् हरिः ॐ साकम् जानागुम् सप्तथमाहुरे कजम् षडुद्यमारुषजो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः को नु मर्या अमिथितः
सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याज सखिविदगुं सखायम् न तस्य वाच्यपि भागो अस्ति यदेकं शृणोत्यलगं शृणोति न हि प्रवेदसकृतस्य पन्थामिति अर्तुर्दुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगुंशकावल्गाः शुक्लकृष्णौ च साष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः पैषकृत्प्रथमस्मृतः अमो नादयतेत्यन्यान् अमोघुश्च परिरक्षतः एता वाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणम् कालपर्यये विशेषणम् तु वक्ष्यामः अर्तूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेनावर्तते सः निजहन् पृथिवीगुम् सर्वाम् ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरीणम् कर्मफलम् वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेनाव्यथयन्निव रुरुलक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषे या वै प्रजाभ्रग्गृह्यन्ते संवत्सरात्ताभ्रग्गृह्यन्ते याः प्रतिष्ठन्ति संवत्सरे ताः प्रतिष्ठन्ति वर्षाभ्य इत्यर्थः हरिः ॐ।